द्वितीयोध्याय देवताओं के तेज से देवी का प्रादुर्भाव और महिषासुर की सेना का वध। विनियोग। ओम मध्यम चरित्रस्य विष्णु ऋषि महालक्ष्मीर्देवता उष्णिक्षंद शाकंभरी शक्ति दुर्गा बीजम वायुस्तत्व यजुर्वेद स्वरूपम श्री महालक्ष्मी प्रीत्यर्थम मध्यम चरित्र जपे विनियोग। ध्यानम। ओम अक्षस्त्र कपुर्षुम गदेशु कुलिशम पद्मम धनुष्कुंडिकां दंडम शक्तिमसिं च चर्म जलजम घंटां सुराभाजनम शूलं पाशसुदर्शने च दधतिं हस्ते प्रसन्नाननां सेवे शैरिर्भमर्दनीमिः महालक्ष्मीं सरोजतिष्ठताम्। ओं ह्रीं ऋषिवाच देवासुरमभूद्यदुं पूर्णमब्द शतं पुड़ा महिषे सुरानामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यं देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः ततः पराजिता देवाः पद्योनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रे स गरुडध्वजौ यथावृतं तयोस्तदुन्महिषासुरचेष्टितम् त्रिदशाः कथयामासुर्देवविभवविस्तरं सूर्ये इन्द्राग्न्यनीलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति। स्वर्गा निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेन दुरात्मना एतद्यः कथितं सर्वमरारिविचेष्टितमं शरणं वो प्रपन्ना समोप्रपन्नाः समोवधस्तस्य विचिन्त्यताम्। इत्थं निशम्य देवानां वचांसि मधुसूदनः चकार कोपं शम्भुश्च भ्रुकुटिकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदना ततः निश्चक्रां महतेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं समूहते जस्तच्चैकयं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र ततेजः सर्वदेव शरीरजम एकस्थं तद्भुन्नारी व्याप्तलोकत्रयं त्विषा यद्भूच्छाम्भवः तेजस्तेनाजायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा। सौम्येन स्तनयोर्युग्मं मध्यं चेन्द्रेण चाभवत वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुलयोर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनतृतीयं जज्ञे तथा पावक तेजसा भ्रुवो च सन्ध्ययोस्तेजः श्रवणावनीलस्य च अन्यसां चैव देवानां सम्भवस्तेजसां शिवा। ततः समस्तदेवानां तेजोराशि समुद्भवां तां विलोक्यं मुदं प्रापुरमरामहिर्सादिताः। शूलधुनिष्कृष्य ददौ तस्यै पिनाग्धृकः
चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतौ दत्त्वांशापं वानपूर्णे तथे शुधि वज्रमिन्द्रः समुत्पाद्य कुलिशाधर्मराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावतात् गजात् कालदण्डाद्यमो दण्डं पाशं चाम्बूपतिर्ददौ प्रजापतिश्चक्षुमालां ददौ ब्रह्माकमण्डलं समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालस्य दत्तवान् खड्गः तस्याश्चर्म च निर्मलं क्षीरोदश्चामलं हारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रवृत्ते युद्धं तथा देव्या सुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादिपितादिगन्तरं महिषासुरसेना चक्षुराक्षो महासुरः युयोधे चतुर्बलान्वितः रथानां युतेः षड्भिरुदग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च न्यूतैरशिरोमा महासुरः अयुतानां सतेः षड्भिर्वाभिषड्भिवार्सकलो युधेरने गजवाजिः सहस्रो घैरनेकैः परिवारितः वृतोस्थाना रथानां कोट्या च युद्धे तस्मिन् युध्यत बिडालाख्यो युतानां च पञ्चाशद्भिरथायुतेः युधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्र यूतसो रथनागहैर्वृताः युधः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रेस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभुन्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिर्भिर्मूसलैस्तथा युयुधः संयुगे देव्या खड्गैः परशुपट्टिशैः केचित् चिक्षिपुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचकर्मुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायास्तानना देवी स्तूयमाना सुरर्षभिः मुमोच्छासुरदेहेषु शस्त्राण्यस्त्राणि चैश्वरी सोऽपि क्रुद्धो धुत्सटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेषुहुताशनः निःश्वासान् मुमुचे यांस युध्यमानारण्यम्बिका त एव सद्यः सम्भूता गणाः शतसहस्रशः युधधुस्ते परशुर्भिर्भिन्दिपालशिपट्टिशैः नास्यन्तो सुरगणान् देवी शक्त्युपबृहिंताः अवाद्यन्त पट्टहान् गणाः शङ्खस्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन वद्या शक्तिर्वृष्टिभिः खड्गादिभिश्च शतशो निजघान् महासुरान् पात्यामास चैवान्यान् घण्टास्वने विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयत केचिद्विधा कृतास्तिक्षणैः
खड्गपाते स्थापने विपोथिता निपातेन गद्या भुवि सेरथे वेमुश्च केचिद्रुधिरहं मूसलेन भृशं हताः केचिन्पतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तराः सरौघेन कृताः केचिन्द्रनाजीरे सेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः केषाञ्चिद् बाहवश्छिन्नांसि छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्ये सामन्ये मध्ये विदारिताः विच्छिन्नं जङ्घास्त्वपरे पेतुर्भ्यां महासुराः एकबाहक्षीचरणाः केचिदिव्यादिधा कृताः छिन्ने अपि चान्ये शिरसि पतिताः पुनरुत्थिताः। कबन्धायुधैर्दिव्या गृहीतपरमायुधाः रणिताश्चापरे तत्र युद्धे तुर्यलयाश्रिताः कबन्धाश्छिन्नशिरसः खड्गशकत्र्युष्टिपाण्यः तिष्ठेति भाषन्तो देवी मन्ये महासुराः पातिते रथा नागा स्वस्वैरसुरेश वसुन्धरा अगम्या सा भुव तत्र यत्रा भूत्स महारणः शोणितौघा महारद्यः सद्यस्तत्र प्रशुश्रूः मध्ये चासुरसैन्यस्य वारणासुरवासिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्ये क्षयं यथा बृहन् तृणं दारुमहाचयम् स च सिंहो महानादमुत्सृजन्धुत्केसरः शरीरेभ्यो मरारिणामसुरेव के विचिन्वती देव्या गणेश तैस्तत्र कुतं युद्धं महासुरैः यथैषां तु सूर्देवाः पुष्पवृष्टिमुचो दिवि। ॐ